मधुमत्पादः मधुरत्नविदः मधुमानं वनस्पतिसूर्यः माधवेन्द्रः माधव माधव माधवं मधुस्तम्भयामि मधुवातावधाय मधुनक्तमुतोऽसि मधुमत्पादः मधुरत्नविदः मधुमानं वनस्पतिसूर्यः माधवेन्द्रः माधव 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 मधुस्तम्भयामि मधुवातावधाय मधुनक्तमुतोऽसि मधुमत्पादः मधुरत्नविदः मधुमानं वनस्पतिसूर्यः माधवीर्वन्दनः माधव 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 मधुस्तम्भयामि मधुवातावधाय वनस्पतिसूर्यः माधवीर्वन्दनः माधव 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 मधुस्तम्भयानन्तरम् आदौषधि शर्करास्नवरञ्च करिष्ये भवदं स्वादुपोयदिवजन्मने स्वादुरिन्द्रस्वीतनाम्ने स्वामित्राय वरुणाय वायुवयं बृहस्पते मदाभ्यः शर्करास्नानं समर्पयामि। ॐ स्वादुपोयदिवजन्मने स्वादिन्द्राय स्वीतनाम्ने स्वामित्राय वरुणाय वायुवयं बृहस्पते मदाभ्यः शर्करास्नानं समर्पयामि। ॐ स्वादुपोयदिवजन्मने स्वादिन्द्राय स्वीतनाम्ने स्वादिन्द्राय स्वीतनाम्ने शर्करास्नानं समर्पयानन्तरम् बृहस्पतिपुष्पस्थानं अच्युतमस्ताम्बरोदकेन पूजयामि यावन्निर्याबालपुष्पं राष्ट्रपुष्पणिः बृहस्पति पुष्पस्थानं अच्युतमस्ताम्बरोदकेन पूजयामि। ओं यावन्निर्याबालपुष्पयाष्टपुष्पणिः बृहस्पति पुष्पस्थानं अच्युतमस्ताम्बरोदकेन पूजयामि यावन्निर्या अबालपुष्पयाष्टपुष्पणिः बृहस्पति ಪ್ರಸ್ತುತಸ್ಥಾನ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸ್ನಭಯಾಮಿ. ಎಳ್ನೀರು ಇದು ಮಾಡಿಕೊಡಿ. ಹ್ಞೂ, ಓಪನ್ ಮಾಡ್ಕೊಂಡು. ಎಣ್ಣೆ ಓಪನ್ ಅಂತ ಮಾಡ್ಕೊಡಿ. ಕಾಯಿ ಸರಿಬೇಕೈತಮ್ಮ, ಕೊಡಿ ಸ್ವಲ್ಪ ತಿಂದು ಕಾಯಿ. ಆಯ್ತು, ಇದನ್ನ ಕರ್ಕೋತೀವಿ ಈಗ. ಬಾಯಿ ನೋಡ್ದಾಗ ಹಂಗೆ ಮೊಳಗನೆ. ಹಾಂ, ಕಲ್ಸೋದು ಆಮೇಲೆ ಆಮೇಲೆ ಕಲ್ಸೋದು ಇದಾಗ್ತದೆ. ಸಕ್ಕರೆ ಬೆಲ್ಲ ಮೊಳಕಲಿ. ಓಂ ಯಾವನ್ನಿರ್ಯಾಬಲಪುಷ್ಪಯಾಷ್ಟಪುಷ್ಪಣಿಃ ಪ್ರಸ್ತುತಸ್ಥಾನ ಅಚ್ಯುತಮಸ್ತಾಂಬರೋದಕೇನ ಇನ್ನೊಂದು ಇನ್ನೊಂದು ಐತೆ, ಎರಡೈತೆ. ಏನು? ಓಂ ಯಾವನ್ನಿರ್ಯಾಬಲಪುಷ್ಪಯಾಷ್ಟಪುಷ್ಪಣಿಃ ಬೃಹಸ್ಪತಿ ಪ್ರಸ್ತುತಸ್ಥಾನ ಅಚ್ಯುತಮಸ್ತಾಂಬರೋದಕೇನ ಸ್ನಭಯಾಮನन्तರम् ಆದೌಷಧಿ. ಓಂ ಮುದಂ ನಮ್ಮ ಕೈ ಕೊಡಿ. ಓಂ ಬುದ್ಧಿರ್ಬಲಂಶಾಧೈರ್ಯಂದ್ರಭದ್ರದಾಢ್ಯಾಡಮಾಕುಡಂತನಾಂಜನಾನಂದನ್ಯಂ ಜಾನಕೀಶೋಕನಾಶಂ ಗವಿಷ್ಮತ್ಪಂತಾರ್ವಂದ್ಯಂ ಸೇನಾಯಕಂ ಧ್ಯಾಯಪ್ರನ್నం ಹನುಮತ್ಪ್ರಚೋದಯಾತ್ವೇನ ಕರುಣಾಕರ್ತಮಹಂ. ಹ್ಞೂ. ಮಡಗಿದಾಳೆ ಅಷ್ಟನ್ನು ಮಡಗಿದ್ಯಾ? ಎರಡು ಮಡಗಿದ್ದೀನಿ ಅಷ್ಟೇ. ರೋದಕಂ ಸ್ನಾನಂ ಸಮರ್ಪಯಾಮಿ. ಪೂಜೆ ಮಾಡಿ ನಮಗೆ ಮಕ್ಕಳು. ಎಲ್ಲಿ ಮಾಡ್ಬೇಕು ಮಗ? ಅವು ಇವು ಕೊಡ್ಲಾ? ಹಾಂ, ಇವು ಕೊಡ್ಲಾ ವಾಪಸ್? ಇಲ್ಲ, ಮಡಗು. ಅಲ್ಲೇ ಪೂಜೆ ಮಾಡ್ಬಿಟ್ಟು ಕೊಡ್ತೀರಲ್ಲ. ಎಲ್ಲ ಒಟ್ಟೆ ಮಡಗ್ಬಿಡ್ತೀವಿ. ಬಿಡಲ್ಲ.